शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीलापः शुभो भवेत् न कवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवी देवानामपि दुर्लभम् गोपनीयप्रयत्नेन स्वयोनिरिव पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम् ॐ ह्रीं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लूं हुं क्लीं जूं सा ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ह्रीं ह्रीं क्लीं चामुण्डायै विच्चे ज्वल हंसं लं शं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः केटवहारिण्यै नमस्ते महिषादिनि नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनि जागृतं हे महादेवी जपं सिद्धिं कुरुष्व मे ऐङ्कारी सृष्टिरूपायै ह्रीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तुते चामुण्डा चण्डघाती च ऐङ्कारी वरदायिनि विच्चेजा वैदानित्यं नमस्ते मन्त्ररूपिणि धां धीं धूं दुर्जटे पकड़ि वाग्वीं ॐ वागधीश्वरि क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुंकाररूपिण्यै जं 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 भरागिनि ह्रां ह्रीं ह्रूं भैरवी भद्रे भवान्यै नमो नमः अङ्गं जं तं तं पं यं शं बिन्दुं ऐं हंसं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा पां पीं पुं पार्वती पूर्णा तां कीं कुं केचरी तथा सां श्रीं सौं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे इदं तु कुञ्जिकास्तोत्रम् मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यम् गोपितं रक्ष पार्वती यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठे न तस्य जायते सिद्धिर् अनन्ये रोदनं यथा